नमो नमः। भूटान देशे भवताम सर्वेषाम भूरी भूरी स्वागतम। Bhutan, also known as Druk, the Himalayan kingdom, here is a pictorial journey for you. Dragon, out here, is the symbol of the power against all evil. Welcome to the land of Druk Pass. Chen Pa, Lake Shore, Bhutan. अयम पूर्वी हिमालय स्थितः एकः लघुः रमणीयः च देशः अस्ति। अत्र ड्रैगन अर्थात् दुरित विरोधिनी शक्ति प्रतीकम् भूटानः द्रुक इति नामना अपि विख्यातः अस्ति। यः हिमगिरि राज्यम् एव अस्ति। अत्र प्रस्तुता अस्ति भवतां सर्वेषां कृते भूटानस्य चित्रात्मक यात्रा। Let's start our journey from India. The first range of hills of Himalayas are seen from here. Since ages we call this area Doors. Hope you are aware of tea from Doors. इदानीं प्रारंभं कुर्मः अस्माकं अत्यंत मनोहारिणी चित्र यात्रायाः। यात्रायाः शुभारंभः भवति अस्माकं भारत देशतः एव। हिमालयस्य प्रथम पर्वतमाला इतः एव सुचारुतया दृष्टिगोचरी भवति। अतः एव वयं तत् द्वारम् इति संज्ञया अपि जानीमः। There are two main entry points through land route from India. You may reach by air too. भारतदेशतः प्रवेशस्य द्वौ भूमिमार्गौ स्तः। वायुमार्गेण अपि गन्तुं शक्यते। सः अस्ति रॉयल भूटान एयरलाइंस। This is how I started my maiden journey to Bhutan, the land of Thunder Dragon, plan to visit and enjoy the real pristine forests and cataracts. Kidrusi asit Janja Draganasya Bhumihi iti Bhutan Deshasya Asmakam Prathama Yatra Yojana. Kidrusam Vayam Corona Nantaram Nirmal Vananam Darsanartham Bhutan Gamanam Krutvantaha. एतेषां सर्वेषां विषये अत्र निवेदयिष्यामि। भवन्तः अपि भूटानस्य वास्तविक वनानां च नयनरम्य जलप्रपातानां च दर्शनम् आह्लादनं च कर्तुम् एतादृशीं योजनां कर्तुं शक्ताः। किन्तु गते कोरोना काले Paintings out here is very very vibrant. Those on the walls would definitely catch your attention. There are motifs and mythological characters. अत्रत्यः चित्राणि अतीव लालित्यपूर्णानि सन्ति। भित्तिचित्राणां तुका कथा सत्यम् अतीव चित्ताकर्षकाणि एतानि भित्तिचित्राणि पौराणिक कथाम् अति रोचक रूपेण प्रस्तुति कुर्वन्ति। On the way, you may find some unknown monastery they call Lakham in their tongue. मार्गे भवन्तः बौद्ध धर्मस्य अज्ञात मठान् अपि द्रष्टुं शक्नुवन्ति। मठस्य कृते स्थानिक जनाः लखंग इति शब्द प्रयोगं कुर्वन्ति। मठम् आगत्य स्थानिकाः प्रार्थनां कुर्वन्ति, भगवान् तथागतस्य आशीर्वाद ग्रहणं कुर्वन्ति च। इत्थं भूटानस्य शिल्पस्थापत्यानि बौद्ध धर्मस्य परम्परायाः संग्राहकानि इव भासन्ते। Rivulets where rocks play hide and seek, the murmuring sound is mesmerizing. इदानीं भूटानस्य प्रकृति विषये किञ्चित्। यथा वयं जानीमः यत् भूटानः विश्वस्य एकमेव शून्य कार्बन निष्कासक राष्ट्रम् अस्ति। अत्रत्यः प्रकृतिः वातावरणं च शत प्रतिशतं प्रदूषण विहीनं निर्मलं आह्लादकं च अस्ति। अत्र सन्ति अनेकाः लघु नदीकाः यत्र शीलाः नदी जलेन सह क्रीडनं कुर्वन्ति। नद्याः कलकलनिनादः मंत्रमुग्धं करोति। कोऽपि अत्र आगत्य प्रकृत्याः आनंदसागरे निमग्नः भवेत्।
This pictorial journey will take you to the spellbinding scenic beauties, several historical zones, majestic mountains, and vibrant valleys. भूतानस्य प्राकृतिक सौंदर्यं सत्यमेव नेत्रस्य कृते उत्तमवत् भासते। इयं चित्रात्मक यात्रा भूतानस्य तदेव दृश्य सौंदर्यस्य रसपानं कारयिष्यति। अपि च इयं यात्रा नेष्यति एकं दिव्य लोकं प्रति, यत्र सन्ति अनेकाः ऐतिहासिक दुर्गाः, उत्तुङ्गाः, हिमच्छादित शैलाः, जलपूर्णा उपत्यकाः च। This infotainment on Bhutan, the Himalayan kingdom, will be continued in next video. Bhutan vishayi ki esha gyan manoranjan purna chitra yatra asmakam agami sarjane api pravahamana bhavishyati. Shubham astu.